वीराय नमः। ॐ हनुमते नमः। ॐ मारुतात्मजाय नमः। ॐ तत्त्वज्ञानप्रदाय नमः। ॐ सीतादेवी मुद्राप्रदायकाय नमः। ॐ अशोकवनिकाच्छेत्रे नमः। ॐ सर्वमायाविभञ्जनाय नमः। ॐ सर्वबन्धविमोक्त्रे नमः। ॐ रक्षोविध्वंसकारकाय नमः। ॐ परविद्यापरिहाराय नमः। ॐ परशौर्यविनाशनाय नमः। ॐ परमन्त्रनिराकर्त्रे नमः। ॐ परयन्त्रप्रभेदकाय नमः। ॐ सर्वग्रहविनाशिने नमः। ॐ भीमसेनसहायकृते नमः। ॐ सर्वदुःखहराय नमः। ॐ सर्वलोकचारिणे।